श्रीवाराही अष्टोत्तरशतनामस्तोत्रम्। गिरिचक्ररथारूढ शत्रुसंहारकारिणी क्रियाशक्तिस्वरूपा च दण्डनाथा महोज्ज्वला हलायुधा हर्षदात्री हलनिर्भिन्नशात्रवा भक्तातीतापसमनी मुसलायुधशोभिनी कुर्वन्ती कार्यन्ती च कर्ममाला तरङ्गिनी कामप्रदा भगवती भक्तशत्रुविनाशिनी उग्ररूपा महादेवी स्वप्नानुग्रहदायिनी कोलास्या चन्द्रचूडा च त्रिनेत्रा हयवाहना पाशहस्ता शक्तिपाणिः मुद्गरायुधधारिणी हस्ताङ्कुशा ज्वलन्नेत्रा चतुर्बाहुसमन्विता विद्युद्वर्णा वह्निनेत्रा चतुर्वर्गविनाशिनी करवीरप्रिया माता बिल्वार्चनवरप्रदा वार्ताली चैव वाराही वराहास्या वरप्रदा अन्धिनी रुन्धिनी चैव जम्भिनी मोहिनी तथा स्तम्भिनी चेदि विख्याता देव्यष्टकविराजिता उग्ररूपा महादेवी महावीरा महाद्युतिः क्रातरूपा सर्वेशी अन्तःशत्रुविनाशिनी परिणामक्रमा वीरा परिपाकस्वरूपिणी नीलोत्पलतिलैप्रीता शक्तिषोडशसेविता नारिकेलोदकप्रीता शुद्धोदकसमादरा उच्चाडनी तदिशी च शोषणी शोषणेश्वरी मारणी मारणेशी च भीषणी भीषणेश्वरी त्रासनी त्रासनेशी च कम्बनी कम्बनीश्वरी आज्ञाविवर्तिनी पञ्जादाज्ञाविवर्तिनीश्वरी वस्तुजातेश्वरी चाथ सर्वसम्पादनीश्वरी निग्रहानुग्रहदक्षाश भक्तवात्सल्यशोभिनी क्रातस्वप्नरूपा च बहुधा भक्तरक्षिणी वशङ्करी मन्त्ररूपा हुं बीजेन समन्विता रंशक्तिक्लीं कीलका च सर्वशत्रुविनाशिनी जपध्यानसमाराध्या होमतर्पणतर्पिता दंश्रागराळवदना विकृतास्या महारवा ऊर्ध्वकेशी चोक्रधरा सोमसूर्याग्निलोचना रौद्री शक्तिप्राव्यक्ता चेश्वरी परदेवता विधिविष्णुशिवाध्यक्ष्या मृत्युभीत्यपनोदिनी चितरम्भोरुयुगळा रिपुसंहारताण्डवा भक्तरक्षणसंलग्ना शत्रुकर्मविनाशिनी दाक्ष्यारूढा स्वर्णाभा शत्रुमारणकारिणी। अश्वारूढा रक्तवर्णा रक्तवस्त्राद्यलङ्कृता। जनवश्यकरी माता भक्तानुग्रहदायिनी। दंष्ट्राधृतधरा देवी प्राणवायुप्रदा सदा। धूर्वास्या भूप्रदा चापि सर्वाभीष्टफलप्रदा। त्रिलोचन ऋषिप्रीता पञ्चमी परमेश्वरी। सेनाधिकारिणी चोग्रा वाराही च शुभप्रदा। वाराही च शुभप्रदा। वाराही च शुभप्रदा। इति श्रीवाराही अष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्।